సత్రమేషు మనోజ్ఞవేషాన్ సింహాసనస్థా ఉపచారవత్స వైమానికాశ్య ఆకృష్టలీలారలోకపాలాన్ సజ త్ర స్నే ఉపచారవత్స రాజోపచారవత్స మంచేషు పర్యం సింహాసనస్థాన్ మనోజ్ఞవేషాన్ వైమానికానాం వైమానికానా చరతాం చరతి ఠక్ ప్రత్యయ మరుత అమరాణ మరుత పవనామరౌర ఆకృష్టల గృహీతసౌభాగ్యాన్ ఆకృష్టమరుల్లీలాన్ సాపేక్షమక నరలోకం పాలయయంతీతి నరలోకపాయ తాన్ భూపాలాన్ అపశ్యత్ సర్గేస్మిన్ ఉపజాతి ఛంద రీతయన కామం ప్రత్యర్పితస్వాంగ కాకత్స్థమాయతృపా भूवेन्दुमती निराशम् रतेरिति रतिः स्मरप्रियायाम् च रागे च सुरते स्मृता इति विश्वः रतेः कामप्रियायाः गृहीतानुनयेन स्वीकृतप्रार्थनेन गृहीतरत्यनुनयेन इत्यर्थः सापेक्षत्वेऽपि समासः ईश्वरेण హరే స్వాంగం కామం ఇవ స్థితం కాకుత్స్థం అజం ఆలోకయతాం నృపాణం మన ఇందుమతి నిరాశం వైదర్భీ నిస్పృహం బూవ ఇందూమతి సత్పతి ఏనం విహాయ నాస్మాన్వరిష్యతీిర్థ సర్వాతిశయసౌందర్య అయ్యి భావ वैदर्भनिर्दिष्टमसौ कुमारः क्लृप्तेन सोपानपथेन मञ्चम् शिलाविभङ्गैर्मृगराजशावः तुङ्गम् न गोत्सङ्गमिवारुरोह वैदर्भेति असौ कुमारः वैदर्भेण भोजेन निर्दिष्टम् ప్రదర్శితం మంచం పర్యకం క్లుప్న సువిహితేన సోపానపథేన మృగరాజశావ సింహ పొత పాకోర్భకో పాకోర్భక డిథుక శావక శిశు ఇమర శిలా విభంగై తుంగం ఉన్నతం నగోత్సంగం శైలాగ్రమివ ఆరురోహ परार्ध्यवर्णास्तरणोपपन्नम् आसेदिवान्रनवदासनम् सः भूयिष्ठमासीदुपमेयकान्तिः मयूरपृष्ठाश्रयिणा गुहेन परार्घ्येति परार्घ्याः श्रेष्ठाः वर्णाः नीलपीतादयः यस्य తేన ఆస్తరణ కంబలాదినా ఉపపన్నం సంగతం రత్నవత్ రత్నం ఆసనం సింహాసనం ఆసేదివాన్ అధిష్ఠాన్ సహ అజ మయూరపృష్టాశ్రయినా గుహేన సేనాన్యా సహ సేనానిభూర్గుహర భూయిష్టం అత్యం ఆసీత్ మయూర विचित्ररूपत्वात् तत्साम्यम् रत्नासनस्य तद्द्वारा च तदारूढयोरपीति भावः तासु श्रिया राजपरम्परासु प्रभाविशेषोदयदुर्निरीक्ष्यः सहस्रधात्मा व्यरुचद्विभक्तः पयोमुचाम् पङ्क्तिषु विद्युतेव తాస్వితి తాసూ రాజపరంపరామ్యా కర్యా పయోచా మేఘానాం పంక్తి విద్యుతే సహస్రధా విభక్ తరంగు తరణివ స్వయవ ప్రత్యేకం సక్రామిర్థ ప్రభావిష ఉదయన ఆవిర్భావ దుర్నిరీక్ష్య దుర్దర్శన ఆత్మా श्रियः स्वरूपम् व्यरुचत् व्यद्योतिष्ट द्युद्भ्यो लुङि इति परस्मैपदम् द्युतादित्वात् अङ्प्रत्ययः तस्मिन्समये प्रत्येकम् सङ्क्रान्तलक्ष्मीकतया तेषां किमपि दुरासदं तेजः प्रादुरासीत् इत्यर्थः तेषाम् महार्हासनसंस्थितानाम् థ్యభృతమ్యే రజా రఘుసూనురే కల్పద్రుమామివ పారిజా తా మహార్హాసన సంస్థినా శ్రేష్టసింహాసనస్థానా ఉదారనేపథ్యభృత ఉజ్జ్వలవేషారిణా రాజా మధ్యే కల్పద్రుమాం మధ్యే పారిజా ఇవ సురద్రుమవిశేష ఇవ పంచైతే దేవతరవో మందారిజాతక సంతాన కల్పవృక్షరిచందనంర సహరసూను ధామ్నా తేజసూ పాఠే అతిశయ రరాజ అత్రద్రుమశ పంచాన్యతమ పంచాన్యతమవిశేషవచన ఉపకల్పయంతి మనోరథాని వ్యుత్పత్తి సురద్రుమమాత్రోపలక్షకత ప్రయొక్తంధేయ కల్పా ఇది ద్రుమా కల్పద్రుమా విగ్రహ నేత్రవ్రజా పౌరజనస్ తస్ వియ मदोत्कटे रेचितपुष्पवृक्षाः गन्धद्विपे वन्य इव द्विरेफाः नेत्रेति पौरजनस्य नेत्रव्रजाः सर्वान् विहाय तस्मिन् अजे निपेतुः स एव सर्वोत्कर्षेण ददृशे इत्यर्थः कथमिव मदोत्कटे मदेन उद्भिन्नगण्डे निर्भर मदेवा वन्ये गंधप्रधाने द्विपे गजे रेचिता ह पुष्पाणां कृता ह पुष्पाणाम् रुच्छा ह ये ही ते त्यक्ता पुष्पारुच्छा ह इत्यर्था ह द्रेभा ह भूंगा ह इव दिपस्या वन्यविशेषणम् द्रेभाणाम् पुष्पारुच्छत् त्यागसंभवार्थम् कृतम् त्रिभिः विशेषम् न्दिभिरन्वयज्ञैः सोमार्कवंश्ये नरदेवलोके सञ्चारिते चागुरुसारयोनौ धूपे समुत्सर्पति वैजयन्तीः अथेति अथ अन्वयज्ञैः राजवंशाभिज्ञैः वन्दिभिः स्तुति पाठा कहि ही वंदि न हा स्तुति पाठा कहा इत्यमा रहा स्वामार्का वंशिये स्वामसूर्य भवे नरदेवलोके राजसमूहे स्तुते शति विवेशा इत्युत्तरेण संबंधा हा एवं उत्तर त्रापि संचारिते समंतात् प्रचारिते अगुरुसा रहा योनि हि यस्य तस्मिन् धूपे च वेजयंति हि पताकाः समुत्सर्पति सति अतिक्रम्य गच्छति सति पुरोपकण्ठोपवनाश्रयाणाम् कलापिनाम् उद्धतनृत्यहेतौ प्रध्वातशङ्खे परितो दिगन्तान् तुर्यस्वने मूर्च्छति मङ्गलार्थे पुरेति किञ्च पुरस्य उपकंठे समीपे उपवनानि आश्रयः एषां तेषां कलापिनां बलहिणां उद्द्धत नृच्छहेतो मेघध्वनिसादृश्यात् ताण्डवकारणे प्रद्यमाताः पूदिताः शङ्खाः यत्र तस्मिन् मंगलार्थे मंगलप्रयोजनके तुरियस्वणे वाद्यघोषे परितः सर्वतः दिगन्तां मूर्च्छति प्नुवति सति मनुष्यवाह्यम् चतुरस्रयानम् अध्यास्यकन्या परिवारशोभि विवेशमञ्चान्तरराजमार्गम् पतिम्वराक्लृप्तविवाहवेश मनुष्यवाह्यमिति पतिम् वृणोतीति పతివరా స్వయంవరా అథ స్వయంవరా పతివరా చరీర సంజ్ఞా భృతృవృజిధారి సహితపి ఖచ్చ్ ప్రత్యయ క్లుప్తవివాహవేషా కన్యా ఇందూమీ మనుష్యై వాహ్యం పరివరేణ పరిజన శోభి చతురస్రయానం చతురస్రవాహనం శిబికాం अध्यास्य आरुह्य मञ्चान्तरे मञ्चमध्ये यः राजमार्गः तम् विवेश विधानातिशये विधातुः कन्यामये नेत्रशतैकलक्ष्ये निपेतुरन्तःकरणैर्नरेन्द्राः తస్మిన్ని నేత్రశతా ఏకలక్ష్యే ఏకదృశ్యే కన్యామే కన్యారూపే తస్ విధా విధానాతిశే సృష్టివిశేష నరేంద్రా అంతఃకరణ నిపేతు ఆసనే కలం దేర స్థిత देहानपि विस्मृत्य तत्रैव दत्तचित्ताः बभूवुः इत्यर्थः अन्तःकरणकर्तृके निपतने नरेन्द्राणाम् कर्तृत्वव्यपदेशः आदरातिशयार्थः ताम् प्रत्यभिव्यक्तमनोरथानाम् महीपतीनाम् प्रणयाग्रदूत्यः प्रवालशोभा इव पादपानाम् शृङ्गारचेष्टा विविधा बभूवुः तामिति ताम् इन्दुमतीम् प्रति अभिव्यक्तमनोरथानाम् प्ररूढाभिलाषाणाम् महीपतीनाम् राज्ञाम् प्रणयाग्रदूत्यः प्रणयः प्रार्थना प्रेम वा प्रणयास्त्वमी విశ్రంభయాచమాణ ప్రణయ అగ్రదూత ప్రథమదూతికా ప్రణయప్రకాశకస్యా దూతీత వ్యపదేశ వివిధా శృంగారచేష్టా శృంగారవిా పాదపానా ప్రోభా పల్లవసంపద ఇవ బూవ ఉత్పన్నా అత్ర శృంగారలక్షణం రససుకరే విభావైరనుభావై స్వోచర్వ్యభిచారి నీతరస్య రతి శృంగార ఉచ్యతే రతిావిశేష తచ్చోక్తం త్రైవన్యోన్యవిశేషస్థాయి ఇచ్చా రతిస్మృతేష్టాశబ్దనుభావ ఉచ్యేపీ త్రైవ ఉం మనోగతం సాక్షాత్ స్వహేతుం వ్యంజయంతి తేనుభావా ఖ్యాత భ్రూ విక్షేపస్మితదయ తే చతుర్థిగా బుద్ధ్యారంభ సంభవా త్రారంభసంభవాన్ చేష్టాశ్దోక్ అనుభవాన్ క్చిత్ ఇది శ్లోకై వక్ష్యతింగారాభాస అయ్రైవ ప్రతిపాదనాత్ तदुक्तम् एकत्रैवानुरागश्चेत् तिर्यक्शब्दगतोऽपि वा योषिताम् बहुसक्तिश्चेत् रसाभासः त्रिधा मतः इति श्रृङ्गारचेष्टाः बभूवुः इत्युक्तम् ताः एव दर्शयति कश्चित्कराभ्याम् उपगूढनालम् आलोलपत्राभिहतद्विरेफम् रजोऽभिरन्तःपरिवेषबन्धि लीलारविन्दम् भ्रमयाञ्चकार कश्चिदिति कश्चित् राजा कराभ्याम् पाणिभ्याम् उपगूढनालम् गृहीतनालम् आलोलैः चञ्चलैः पत्रैः अभिहताः ताडिताः द्विरेफाः भ्रमराः येन तत् तथोक्तम् రజోభి పరాగై అంత పరివేషం మండలం బధ్నాత అంతఃపరివేషన్ లీలారవింద్రమయాచకారరసీలారవిందవత్ అహం భ్రమయత్య నృపాయ హస్తూర్ణక అయలక్షణక ఇందూమ్య విస్ర విలాసి మంసాపరో విలాసీ రువిద్ధాంగదకోిలనం ప్రాళంబముష్యవకాశం నినాయసాచీకృతారుస్రస్తమితి విలసనశీల విలాసీ వౌ కషలసత్స్రంభి ఘినుయ అపర రాజా అంసాత్ విశ్రస్తం రత్నాం రత్నం యదంగదం కేయూరం తస్య కోటిలం ప్రాళంబం ఋజులంబినీ స్రజం ప్రాళంబం ఋజులంబి సత్ ప్రావారం ప్రావారర పాఠే ఉత్తరీయం వస్త్రం ఆకృష్య ఉద్ధృత్య సాచీకృతం చారు చారుం ఎ సథోక్ సన్యవకాశం స్వస్థానం నినాయ ప్రాక్షేణ పరిరప్స్ నృపాయ గోపనీయ అంగి అస్తి త ప్రవృణుత ఇందూమత్యభియిగ్రాంగులి किञ्चित् किञ्चित्समावर्जितनेत्रशोभः तिर्यग्विसंसर्पि नखप्रभेण पादेन हैमम् विलिलेखपीठम् आकुञ्चितेति ततः पूर्वोक्तात् अन्यः अपरः राजा किञ्चित् समावर्जितनेत्रशोभः ईषत् अर्वाक् पातितनेत्रशोभः सन् ఆకుంచితాహ ఆభుగ్నాహ యస్య ఆకుంచిత ఆనా అగ్రాంగులయ్విసర్పిణ్య నఖప్రభా యనం హిరణ్మయ విలిఖ లిఖితవాన్ పాదంగులీనా ఆకుంచమీపం ఆగచ్చిప్రాయ భూమి విలేఖక అయ अपलक्षणकः इति इन्दुमत्याशयः भूमिविलेखनम् तु लक्ष्मीविनाशहेतुः निवेश्य वामम् भुजमासनार्थे तत्सन्निवेशादधिकोन्नताम् सः कश्चिद्विवृत्तत्रिकभिन्नहारः सुहृत्समाभाषणतत्परोऽभूत् నివేశ్యేతి కిత్ రాజా వామం భుజం ఆసనాథే సింహాసనైకదేశే నివేశ్య సంస్థాప్యసన్నివేశా వామభుజస్ సన్నివేశా సంస్థాపనా అధికోన్నతోసంసన్ వివృత్తే పరావృత్తే త్రికే త్రికప్రదేశే భిన్నహారుంఠితహారృష్టవంశాధరేత్రింర సుహృత్సమాషణతర అభూత్ వామపాశ్వవర్తిన మిత్రేణ సంభాషితు ప్రవృత్తే ప్రవృత్త అత్యవృత్తం ఘటతే తంగే నివేత సహర్త కే ఇది నృపాయ పర దృష్ట పరాంయకర్త ఇది ఇందూమత్యప్రాయ విలాసిని విభ్రమద్ర ఆపాండూరం కేతకబర్హమన్య ప్రియా నితంబోసన్ని గ్రై విలాసిని అలాసి ప్రియా విభ్రమా దంతపత్రం దంతపత్రభూతం ఆపాండు కేతకబర్హం కేతకదలం దలే బర్హంర ప్రియానితంబే ఉచిత సన్నివేశ అభ్యస్తనిక్షేపణ నఖాగ్రై विपाटयामास विदारयामास अहम् तव नितम्बे एवम् नखव्रणादीन् दास्यामीति नृपाशयः तृणच्छेदकवत् पत्रपाटकः अयम् अपलक्षणकः इति इन्दुमत्याशयः कुशेशयाताम्रतलेन कश्चित् करेण रेखाध्वजलाञ्छनेन ప్రభయాను ప్రభయానువిద్ధాన్ ఉదీరయామా సలీలమక్షాన్ కుశేషయేతి కశ్చిత్ రాజ కుశేషయం శతపత్రం ఇవ ఆతామ్రం తలం యొక్క తేన శత కయమర రేఖారూప ధ్వజ లాంఛనం యొక్క తేన కరేణ అంగుళీ భవాని అంగులీయాని ఊర్మికా అంగులీయకమర్మికార జివామూలాంగులే ఛి ఛ ప్రతయ రత్నా అంగులీయాన్ని తాం ప్రభయా అనువిద్ధాన్ వ్యాప్తాన్ అక్షాన్ పాశాన్ అక్షాస్ దాశకాశ సలీలం ఉదీరమాస ఉేప అహం యా సహరస్ నృపాయ అక్షచాతుర్ేణ కష అయ్యుమత అక్షై మా దీవ్యేతిషేధా క్చిద్యథాగమవస్థితేసన్నివేశ్యతిలఘినిీవ

गर्भे येषां तानि अङ्गुलिरन्ध्राणि यस्य तम् एकं करं व्यापारयामास किरीटवत् मम शिरसि स्थितामपि त्वाम् भारम् न मन्ये इति नृपाभिप्रायः शिरसि न्यस्तहस्तः अयम् अपलक्षणकः इति इन्दुमत्यभिप्रायः ततो नृपाणाम् श्रुतवृत्तवंशा गल्भा प्रतिहाररक्षी प्राक्सन्निकर्षम् मगधेश्वरस्य नीत्वा कुमारीमवदत्सुनन्दा तत इति ततः अनन्तरम् नृपाणाम् श्रुतवृत्तवंशा श्रुतनृपवृत्तवंशा इत्यर्थः सापेक्षत्वेऽपि समासः प्रगल्भा వాగ్మి సునందనందాఖ్యా ప్రతిహారం రక్షతీతి ప్రతిహారరక్షీ ద్వారపాలికాణ్యణ్ ప్రత్యయ టిడ్ాణ్వయస్ దఘ్నప్ఠక్ఠ్కరపీప్ాక్ ప్రథమం కుమరీం ఇందూమతిం మగధేశ్వరస్ సన్నికర్షం సమీపం నీవాత్ంసాతుల్యం तेन तुल्यम् क्रिया चेत् वतिः इति वतिप्रत्ययः अवदत् असौ शरण्यः शरणोन्मुखानाम् अगाधसत्त्वोमगधप्रतिष्ठः राजा प्रजारञ्जनलब्धवर्णः परन्तपो नाम यथार्थनामा असाविति అసౌ రాజా అసావితి పురోవర్తినో నిర్దేశర్రావ్యం శోన్ముఖానాథినా శ్యరణే రక్షణ సాధు తత్ర సాధు ఇది యత్ ప్రత్యయ శక్తి నిర్మూలైవ అగాధసత్వ గంభీరస్వభావ సుణే పిశాచాద बले द्रव्यस्वभावयोः इति विश्वः मगधाः जनपदाः तेषु प्रतिष्ठा आस्पदं यस्य सः मगधप्रतिष्ठः प्रतिष्ठाकृत्यमास्पदम् इत्यमरः प्रजारञ्जने लब्धवर्णः विचक्षणः यद्वा प्रजारञ्जनेन लब्धोत्कर्षः परान् शत्रून्तापयतीति परन्तपः परन्तपाख्यः द्विषत्परयोस्तापेः इति खच्प्रत्ययः खचि ह्रस्वः इति ह्रस्वः अरुर्द्विषदजन्तस्य मुम् इति मुमागमः नामेति प्रसिद्धौ यथार्थनामा शत्रुसन्तापनादिति भावः कामम् नृपा सन्तु सहस्रशोऽन्ये राजन्वतीमाहुरनेन भूमिम् సంకులాపి జ్యోతిష్మతి జ్యోతిష్మతిమసైవరాత్రి కామమితి అన్యే నృపామ సహస్రశ సంతు భూమి అనేన రాజన్వత శోభనరాజవతీం ఆహు నైతాదృక్ క్చిత్ అస్థ సురాే రాజన్వాన్ సత్త राजजवान्मर सौराज्ये सौराज्येतना साधु तथा नक्षत्र अश्वियादि ताराभि साधारण ज्योति ग्रहै भौमिकुलात्रि चंद्रमस ज्योति इति अस्ती नान्येन ज्योतिषा इत्यर्थः क्रियाप्रबन्धादयमध्वराणाम् अजस्रमाहूतसहस्रनेत्रः शच्याश्चिरम् पाण्डुकपोलम्बान् मन्दारशून्यानलकांश्चकार क्रियेति अयम् परन्तपः अध्वराणाम् क्रतूनाम् क्रियाप्रबन्धात् अनुष्ठानसातत्यात् అవిచ్ఛిన్నా అనుష్ఠానా అజస్రం నిత్యం ఆహూత ఆహూతహస్రనేత్ర సన్ చిరం శచ్యా అలకాన్ పాండుకపోలయో స్రస్తన్ పచాద్యచ్ మందారై కల్పద్రుమకూసుమై శూన్యాంచారోషితర్తృకా హి కేశస్కారంతి ప్రోషితే మలినా

నేత్రోత్సవం పుష్పూరాంగనా అనేతి వరేణ్యేన వరణీయన వృణోతే ఔణాదిక ఏణ్య ప్రత్యయ అనె రాజా గృహ్యమాణం పాణిం ఇచ్చసి చేహణం ఇచ్చసి చేవే ప్రవేశకాళ ప్రతన సంశ్రితనా राजभवनगवाक्षस्थितानाम् पुष्पपुराङ्गनानाम् पाटलिपुराङ्गनानाम् नेत्रोत्सवम् कुरु सर्वोत्तमानाम् तासामपि दर्शनीया भविष्यसीति भावः एवम् तयोक्ते तमवेक्ष्य किञ्चित् विस्रंसि दूर्वाङ्कमधूकमाला रुजुप्रणामक्रिययैव तन्वी తయా మిం తనంద ఉరంతపం అవేక్ష్యిద్విస్రంసి దూర్వాంకా దూర్వాచి మధూకమాడపుష్పమా మధూకే గుడపుష్పమధుద్రుమౌ వర్ణే शिथिलप्रयत्नेति भावः तन्वी इन्दुमती एनम् नृपम् अभाषमाणा रुज्वा भावशून्यया प्रणामक्रिययैव प्रत्यादिदेश परिजहार तांसैव वेत्रग्रहणे नियुक्ता राजानन्तरम् राजसुताम् निनाय समीरणोत्थेऽवतरङ्गलेखा पद्मान्तरम् मानसराजहंसीम् तामिति सैव नान्या चित्तज्ञत्वात् इति भावः वेत्रग्रहणे नियुक्ता दौवारिकी सुनन्दा ताम् राजसुताम् राजान्तरम् अन्यम् राजानम् निनाय नयतिः द्विकर्मकः कथमिव సమీరణోత్ వాతోత్పన్నా తరంగలేఖా ఊర్మి పే సరసి యా యాజహంసీ తా పద్మాంతరమివ జాదైనామయమంగనాథ సురాంగనాథితౌవనశ్రీ వినీతనాగ సూత్ర पदं जगादेति एनाम् इन्दुमतीं जगाद किमिति अयम् अङ्गनाथः अङ्गदेशाधीश्वरः सुराङ्गनाभिः प्रार्थिता कामिता यौवनश्रीः यस्य सः तथोक्तः पुरा किल एनम् इन्द्रसाहाय्यार्थम् इन्द्रपुरगामिनम् अकामयन्त అప్సరస ప్రసిద్ధి కిచ సూత్రై గజశాస్త్రకృద్భి పాళకాది మహర్షి వినీతనాగ శిక్షతి ఐతిహ్యే అత భూమిగతో ఐంద్రం పదం ఐశ్వర్య భుంక్తే భూలూకే స్వర్గసుఖం అనుభవతీతర్థాప్సరో దేవర్షిసే్యం ఐంద్రపదశబ్దా పురా కిల కుతిత్ శాపకారణా భువం అవతీర్ణం దిగ్గజవర్గం ఆలోక్య స్వయక్ ఇంద్రాభ్యనుజయా ఆనీతై ది ప్రణీతేన శాస్త్రేణ గజాన్ వశీకృత్య భువి సంప్రదాయ ప్రావర్తయత్ కథా గీయతే अनेन पर्यासयताश्रुबिन्दून् मुक्ताफलस्थूलतमान्स्तनेषु प्रत्यर्पिताः शत्रुविलासिनीनाम् उन्मुच्यसूत्रेण विनैव हाराः अनेनेति शत्रुविलासिनीनां स्तनेषु मुक्ताफलस्थूलतमान् अश्रुबिन्दून्

निसर्गभिन्नास्पदमेकसंस्थम् अस्मिन्द्वयम् श्रीश्च सरस्वती च कान्त्या गिरा सूनृतया च योग्या त्वमेव कल्याणि तयोस्तृतीया निसर्गेति निसर्गतः स्वभावतः भिन्नास्पदम् भिन्नाश्रयम् सहावस्थानविरोधीत्यर्थः श्रीश्च सरस्वती चेति द्वयम् अस्मिन् अङ्गनाथे एकत्र संस्था स्थितिः यस्य तदेकसंस्थम् उभयमिह सङ्गतमित्यर्थः हे कल्याणि बह्वादिभ्यश्च इति ङीष् कान्त्या सूनृतया सत्यप्रियया गिरा च योग्या संसर्गार्हा त्वमेव तयोः श्रीसरस्वत्योः तृतीया समानगुणयोः युवयोः दाम्पत्यम् युज्यत एव इति भावः दक्षिणनायकत्वम् चास्य ध्वन्यते तदुक्तम् तुल्योऽनेकत्र दक्षिणः इति अथाङ्गराजादवतार्यचक्षुः याहीतिजन्यामवदत्कुमारी नासौ न ना काम्यो न च वेद सम्यक् द्रष्टुम् न स भिन्नरुचिर्हि लोकः अथेति अथ कुमारी अङ्गराजात् चक्षुः अवतार्य अपनीयेत्यर्थः जन्याम् मातृसखीम् जन्यामातृसखीमुदोः इति विश्वः सुनन्दाम् याहि गच्छ इत्यवदत् यातेति जन्यान अवदत् इति पाठे जनीम् वधूम् वहन्तीति जन्याः वधूबन्धवः यात गच्छत इति अवदत् जन्यो वरवधूज्ञातिप्रियतुल्यहितेऽपि च इति विश्वः अथवा जन्याः वधूभृत्याः भृत्याश्चापि नवोढायाः इति केशवः संज्ञायां जन्या इत्यादिना यत्प्रत्ययान्तो यद निपातः यदत्राह वृत्तिकारः वधूम वधूम् वहन्तीति जन्या जामातुर्वयस्याः इति यच्चामरः जन्याः स्निग्धा वरस्य ये इति तत्सर्वम् उपलक्षणार्थमिति अविरोधः न चायम् अङ्गराजनिषेधः दृश्यदोषान्नापि द्रष्टुदोषात् इत्याह नेत्यादिना असौ अङ्गराजः కామ్యమనీయో నేతి కామ్యే సా కరీక్ ద్రష్ుమ్ వివేక్తు వేదేతి నేదైవేర్థూ లోక జన భిన్నరుచిర్హి రుచిమిత్ కస్మైచిత్ రోచతే ఇచ్చా నియన్తుం శాని భావ ततः परम् दुष्प्रसहम् द्विषद्भिः नृपम् नियुक्ता प्रतिहारभूमौ निदर्शयामास विशेषदृश्यम् इन्दुं नवोत्थानमिवेन्दुमत्यै तत इति ततः अनन्तरं प्रतिहारभूमौ द्वारदेशे नियुक्ता दव्वारिकी स्त्रीद्वार्द्वारम् प्रतीहारः इत्यमरः द्विषद्भिः शत्रुभिः दुष्प्रसहम् दुःसहम् शूरमित्यर्थः विशेषेण दृश्यम् दर्शनीयम् रूपवन्तमित्यर्थः परम् अन्यं नृपम् नवोत्थानं नवोदयम् इन्दुमिव इन्दुमत्यै निदर्शयामास अवन्तिनाथोऽयम् उदग्रबाहुः विशालवक्षास्तनुवृत्तमध्यः आरोऽप्यचक्रभ्रममुष्णतेजाः त्वष्ट्रेव यत्नोल्लिखितो विभाति अवन्तीति उदग्रबाहुः दीर्घबाहुः विशालवक्षाः तनुवृत्तमध्यः कृशवर्तुलमध्यः अयम् राजा अवन्तिनाथः अवन्तिदेशाधीश्वरः ష్ట్రా వికర్మ భర్తుసహమానయా దుహిత్ర సేవ్యా ప్రాార్థితే శేష్రభ్రమం చక్రాకార శోత్తేజనయంత్రం భ్రమోంబునిర్గమె భ్రాంతౌ కుఖ్యే శిల్పియంత్రకే విశ్వ ఆరోప్య యత్న ఉల్లిఖిత ఉష్ణతేజా సూర్య ఇవ వి అత్రమాకండేయ त्वनुज्ञातः शाकद्वीपे विवस्वता भ्रममारोप्य तत्तेजः शातनायोपचक्रमे इति अस्य प्रयाणेषु समग्रशक्तेः अग्रेसरैर्वाजिभिरुत्थितानि कुर्वन्ति सामन्तशिखामणीनाम् रोहास्तमयम् अस्येति समग्रशक्तेः शक्तित्रयसम्पन्नस्य अस्य अवन्तिनाथस्य प्रयाणेषु जैत्रयात्रासु अग्रेसरैः वाजिभिः अश्वैः उत्थितानि रजांसि सामन्तानाम् समन्ताद्भवानाम् राज्ञाम् ये शिखामणयः चूडामणयः तेषाम् प्रभाप्ररोहास्तमयम् तेजोंकुरनाशं कुर्वन्ति नासीरैरेव अस्य शत्रवः पराजीयन्ते इति भावः असौ महाकालनिकेतनस्य वसन्नदूरे किल चन्द्रमौलेः तमिस्रपक्षेऽपि सह प्रियाभिः असाविति असौ अवन्तिनाथः महाकालम् नाम स्थानविशेषः तदेव निकेतनम् स्थानम् यस्य तस्य चन्द्रमौलेः ईश्वरस्य अदूरे समीपे वसन् अत एव हेतोः तमिस्रपक्षे कृष्णपक्षेऽपि प्रियाभिः सह ज्योत्स्नावतः प्रदोषान् రాత్రీ నిర్విశతి అనుభవతి కిల నిత్యోత్స్నావిహారేత్య భావ అనేనయూనా సహ పార్థివేన రంభోరు కచ్చిన్మనసోరుచిస్ సిరంగాలకంపితా విహర్తుద్యానపరంపరా अनेनेति रम्भे कदलीस्तम्भाविव ऊरू यस्याः सा रम्भोरूः तस्याः सम्बोधनम् हे रम्भोरु ऊरूत्तरपदादौपम्ये इत्यूङ्प्रत्ययः नदीत्वाद्ध्रस्वः यूना अनेन पार्थिवेन सह सिप्रा नाम तत्रत्या नदी तस्याः तरङ्गाणाम् अनिलेन कम्पितासु उद्यानानां परम्परासु पङ्क्तिषु विहर्तुम् ते तव मनसः रुचिः कच्चित् स्पृहा अस्ति किम् इत्यर्थः अभिष्वङ्गे स्पृहायाम् च गभस्तौ च रुचिः स्त्रियाम् इत्यमरः तस्मिन्नभिद्योतितबन्धुपद्मे प्रतापसंशोषितशत्रुपङ्के बबन्धसानोत्तमसौकुमार्या भानुमतीव भावम् तस्मिन्निति उत्तमसौकुमार्या उत्कृष्टाङ्गमार्दवा सा इन्दुमती अभिद्योतितानि उल्लसितानि बन्धवः एव पद्मानि येन तस्मिन् प्रतापेन तेजसा संशोषिताः शत्रवः एव पङ्काः कर्दमाः येन तस्मिन् तस्मिन् अवन्तिनाथे कुमुद्वती कुमुदनडवेतसेभ्यो ड्मतुप् इति ड्मतुप्प्रत्ययः भानुमती अंशुमतीव भावं चित्तं न बबन्ध न तत्र अनुरागम् अकरोत् इत्यर्थः बन्धूनाम् पद्मत्वेन शत्रूणाम् पङ्कत्वेन च निरूपणम् राज्ञः सूर्यसाम्यार्थम् तामग्रतस्तामरसान्तराभाम् अनूपराजस्य गुणैरनूनाम् विधाय सृष्टिम् ललिताम् विधातुः जगादभूयः सुदतीम् सुनन्दा तामिति सुनन्दा तामरसान्तराभाम् पद्मोदरतुल्यकान्तिम् कनकगौरीम् इत्यर्थः गुणैः अनूनाम् अधिकाम् इत्यर्थः शोभनाः दन्ताः यस्याः सा सुदती वयसि दन्तस्य दतृ इति दत्रादेशः उगितश्च इति ङीप् ताम् प्रकृतां प्रसिद्धाम् वा विधातुः ललितां सृष्टिं मधुरनिर्माणाम् स्त्रियमित्यर्थः अनुगताः आपः येषु ते अनूपाः नाम देशाः ऋक्पूरब्धूः पथाम् आनक्षे इत्यप्रत्ययः समासान्तः ऊदनोर्देशे इत्यूदादेशः तेषाम् राज्ञः अनूपराजस्य अग्रतः विधाय व्यवस्थाप्य भूयः पुनः जगाद सङ्ग्रामनिर्विष्टसहस्रबाहुः अष्टादशद्वीपनिखातयूपः अनन्यसाधारणराजशब्दः बभूवयोगी किल कार्तवीर्यः संग्रामेति संग्रामेषु युद्धेषु निर्विष्टाः अनुभूताः सहस्रं बाहवः यस्य सः तथोक्तः युद्धादन्यत्र द्विभुजः एव दृश्यते इत्यर्थः अष्टादशसु द्वीपेषु निखाताः स्थापिताः यूपाः येन सः तथोक्तः सर्वकृतयाजी सार्वभौमश्चेति भावः जरायुजादि, जरायुजादिसर्वभूतरञ्जनात् अनन्या साधारणा राजा शब्दा ऐश्वर्या सा योगी ब्रह्मा वित्तवानः इत्यर्था सकेला भगवता दत्तात्रेयात लब्धयोगा इति प्रसिद्धि ही कृतवीर्य ऐश्वर्य पुमान् कार्तवीर्यो नाम राजा बभुव केला इति अयम्च अस्चमयिमा सर्वोपि दत्तात्रेय वरप्रसाद लब्धा इति भारते दृश्यते अकार्यचिन्ता समकालमेव प्रादुर्भवन्श्चापधरः पुरस्तात् अन्तः शरीरेष्वपि यः प्रजानाम् प्रत्यादिदेशाविनयम् विनेता अकार्येति विनेता शिक्षकः यः कात्तवीर्यः अकार्यस्य असत्कार्यस्य चिन्तया च అహం చౌర్యాదికం కరిష్యామి బుద్ధ్య సమకాల ఏకకాలమే యథాథా పురస్త్రే చాపధర ప్రాదుర్భవన్సన్ ప్రజానా జనా ప్రజా సత్త జనేమర అంతఃశరీర అంతఃకరణు శరీరశబ్దిన ఇంద్రియం లక్ష్యతే అవినయమని ప్రత్యా మానసాపరాధమ निवारयामास इत्यर्थः अन्ये तु वाक्कायापराधमात्र प्रतिकर्तारः इति भावः ज्याबन्धनिष्पन्दभुजेन यस्य विनिश्वसद्वक्त्रपरम् परेण कारागृहे निर्जितवासवेन लङ्केश्वरेणोषितमाप्रसादात् ज्याबन्धेति यायाह मौर्व्याह बन्थेन बन्धनेन निस्पन्धाः निश्चेष्टाः भुजाः यस्य तेन विनिश्वसन्ति याबन्धो परोधात् दीर्घं निश्वसन्ति वक्त्रपरम्परा दशमुखी यस्य तेन निर्ज्यत वासवेन इन्द्रविजयिना अत्र इन्द्रआदयोपि अनेन जतप्रायाह एव इति भावः लंकेश्वरेण

स्यान्वये भूपतिरेषातः प्रतीप इत्यागमवृद्धसेवी येन श्रियः संश्रय दोषरूढम् स्वभावलोलेत्ययशः प्रमृष्टम् तस्येति आगमवृद्धसेवी श्रुतवृद्धसेवी प्रतीपः इति ख्यातः इति विशेषः एषः भूपतिः ర్తవీర్య అన్వయే వంశే జాయ ప్రతీపేన సంశ్రయస్ ఆశ్రయంస దోషై వ్యసనాది ఉత్పన్నం శ్రియ సంబి స్వోలా ప్రకృతిచంచేం రూప దుష్కీర్తి ప్రమృష్టం నిరస్తం దుష్టాశ్రయత్యాగశీలా శ్రియ प्रकृतिचापलप्रवादः मूढजनपरिकल्पितः इत्यर्थः अयम् तु न कदाचिदपि श्रिया त्यज्यते इति भावः आयोधने कृष्णगतिं सहायं अवाप्ययः क्षत्रियकालरात्रिम् धारांशिताम् रामपरश्वधस्य सम्भावयत्युत्पलपत्रसारा आयोधन इति यः प्रतीपः आयोधने युद्धे कृष्णगतिम् कृष्णवर्त्मानम् अग्निम् सहायम् अवाप्य क्षत्रियाणाम् कालरात्रिम् संहाररात्रिम् इत्यर्थः रामपरश्वथस्य जामदग्न्यपरशोः द्वयोः कुठारः स्वधितिः परशुश्च परश्वधः इत्यमरः शिताम् तीक्ष्णाम् धाराम् मुखम् खड्गादीनाम् च निशितमुखे धारा प्रकीर्तिता इति विश्वः उत्पलपत्रस्य सार इव सारः यस्याः ताम् तथाभूताम् सम्भावयति मन्यते एतन्नगरजिगीषया आगतान् रिपून् स्वयमेव धक्ष्यामीति भगवता वैश्वानरेण दत्तवरोऽयम् राजा दह्यन्ते च तथागताः शत्रवः इति भारते कथा अनुसन्धेया अस्याङ्कलक्ष्मीर्भव दीर्घबाहोः माहिष्मतीवप्रनितम्बकाञ्चीम् प्रासादजालैर्जलवेणिरम्याम् रेवाम् यदि प्रेक्षितुमस्ति कामः अस्येति दीर्घबाहोः अस्य प्रतिपस्य अंकलक्ष्मीः भव एनम् वृणेश्व इत्यर्थः अर्थः अनेन अयम् विष्णुतुल्यः इति ध्वनिते माहिष्मती नाम अस्य नगरी तस्याः वप्रः प्राकारः एव हितम्भः तस्य काञ्चीं रचनाभूताम् जलानां वेण्या प्रवाहेण दम्याम ओघः प्रवाहो वेणीच इति हलायुतः रेवाम् नर्मदाम् प्रसादजालैः गवाक्षैः जालं समूह आनायो गवाक्षक्षारकावपि इत्यमरः प्रेक्षितं कामः इच्छा अस्ति यदि तस्याः प्रकामं प्रियदर्शनोऽपि न रुचये बभूव शरत्प्रमृष्टाम्बुधरोऽपरोधः शीवपर्याप्तकलोनलिन्याः तस्या इति प्रकामं प्रियं प्रीतिकरं दर्शनं यस्य सोऽपि दर्शनीयोऽपीत्यर्थः सः क्षितीशः शरदा प्रमृष्टाम्बुधरोपरोधः निरस्तमेघावरणः पर्याप्तकालः पूर्णकालः शशी नलिन्याः इव तस्याः इन्दुमत्याः रुचये न बभूव रुचिम् नाजीयनत् इत्यर्थः लोको भिन्नरुचिरिति भावः सा शूरसेनाधिपतिम् सुषेणम् उद्दिश्य लोकान्तरगीतकीर्तिम् भयवंशदीपम् शुद्धान्तरक्ष्या जगदे कुमारी सेति लोकांतरे स्वर्गादावपि गीतकीर्तिम् आचारेण शुद्धयोः उभयोः वंशयोः माता पितृकुलयोः दीपं प्रकाशकम् उभयवंश इत्यत्र उभयपक्षवन् निर्वाहः शूरसेनानां देशानाम् अधिपतिं सुषेणन्नाम नृपतिम् उद्दिश्य अभिसन्धाय शुद्धान्तरक्ष्या अन्तःपुरपालिकया कर्मण्यण् षिढाणि इति ङीप् सा कुमारी जगदे नीपान्वयः पार्थिव एष यज्वा गुणैर्यमाश्रित्य परस्परेण सिद्धाश्रमम् शान्तमिवैत्यसत्त्वैः नैसर्गिकोऽप्युत्ससृजे विरोधः नीपेति यज्वा विधिवदिष्टवान् सुयजोर्ग्वनिप् इति ग्वनिप् ग्वनिप प्रत्ययः एषः पार्थिवः नीपः नाम अन्वयः अस्य इति नीपान्वयः नीपवंशजः यं सुषेणम् आश्रित्य गुणैः ज्ञानमौनादिभिः शान्तं प्रसन्नं सिद्धाश्रमं ऋष्याश्रमम् एत्य प्राप्य सत्वैः गजसिंहादिभिः प्राणिभिरिव नैसर्गिकः स्वाभाविकोऽपि परस्परेण विरोधः उत्ससृजे त्यक्तः यस्यात्मगेहे नयनाभिरामा कान्तिर्हिमांशोरिव सन्निविष्टा हर्म्याग्रसंरूढतृणाङ्कुरेषु तेजोऽविषह्यम् रिपुमन्दिरेषु ఎేతిశో కా్రకిరణా ఇవ నయన అభిరామాషేణ కాంతి శోభా ఆత్మగేహే స్వవనే సన్నిష్టా సక్రా అవిషహ్యం విసోడుమ్ అశక్యం తేజ ప్రతాపస్ హమ్యాగ్రేషు ధనికమందిరప్రాంతషు హమ్యాదిర్ధనినాసహర संरूढाः तृणाङ्कुराः येषाम् तेषु शून्येष्वित्यर्थः रिपुमन्दिरेषु शत्रुनगरेषु मन्दिरं नगरे गृहे इति विश्वः सन्निविष्टम् स्वजनाह्लादकोऽयम् द्विषन्तपश्चेति भावः प्रक्षालनात् वारिविहारकाले कन्यामथुराम् गतापि गङ्गोर्मिसंसक्तजलेवभाति यस्येति यस्य सुषेणस्य वारिविहारकाले जलक्रीडासमये अवरोधानाम् अन्तःपुराङ्गनानाम् स्तनेषु चन्दनानां मलयजानां प्रक्षालनाद्धेतोः कलिन्दः नाम, नाम शैलः యమునా యమునా తత్కన్యామునాీ సూర్యతనయామునాశనస్వసామర మథురా నామ అ రాగరీ తాం గతంగా విప్రకృష్టాపీ మథురాయాంగా సూచయతి అపిశబ్ద కాళిందీ మథురావణాసురవకాళే శత్రుఘ్న నిర్మాస్ వక్ష్యతి कथम् अधुना संभवः इति चिन्त्यम् मथुरा इति शब्दभेदः यद्वा साम्येति गङ्गायाः भागीरथ्याः ऊर्मिभिः संसक्तजलेव भाति धवलचन्दनसंसर्गात् प्रयागात् अन्यत्रापि अत्र गङ्गासङ्गतेव भाति इत्यर्थः सितासितेः गङ्गायमुने इति घण्टापथः त्रस्तेन तार्क्ष्यात् किल कालियेन मणिम् विसृष्टम् यमुनौकसायः वक्षस्थलव्यापि रुचम् दधानः सकौस्तुभम् ह्रेपयतीव कृष्णम् त्रस्तेनेति तार्क्ष्यात् गरुडात् त्रस्तेन यमुना ओकः यस्य तेन నామ కాళియేన నాగ విసృష్టంకిల అభయదాన నిష్క్రయ దంకి ఐతిహ్యే వ్యాపి వస్థలవ్యాపిరుచం మణి దుేణ సకౌస్తుభం కృష్ణం విష్ణుం హ్రేపయతీవ వీడయతీవ వ్రీడయత అర్తిహ్రి ఇదిగా కౌస్తుభమణేర ఉత్కృష్ట అస్య మణితి భావ सम्भाव्यभर्तारममुं युवानम् मृदुप्रवालोत्तरपुष्पशय्ये वृन्दावने चैत्ररथादनूने निर्विश्यतां सुन्दरि यौवनश्रीः सम्भाव्येति युवानम् अमुम् सुषेणम् भर्तारम् सम्भाव्य मत्वा పతిత్వేన పతిన అంగీకృత మృదు ప్రవాళోత్తరా ఉపరి ప్రస్త కోమలపల్లవాయ్యాస్ తస్ చైత్రరథా కుబేరోద్యాత్ అనూనే వృందావనేృందావననామకే ఉద్యానే సుందరి యౌవనశ్రీ యౌవనఫలం నిర్విశ్యత భుజ్యత

అద్రే కందరాసు దరీషు దరీ కందరో వాస్త్రీమర అంభసపృషతై బిందుభిత సిక్త శిలాం శైలేయ శిలాజతు శైలేయవ శిలాపుష్పాఖ్య ఓషధి విశేష కాసార్య వృద్ధ అశ్మపుష్పశీతివాని శైలేయమర శిలాయా ఢ इत्यत्र शिलायाः इति योगविभागात् इवार्थे ढप्रत्ययः तत् गन्धवन्ति शैलेयगन्धीनि शिलातलानि अध्यास्य अधिष्ठाय कलापिनाम बर्हिणाम् नृत्यं पश्य नृपम् तमावर्तमनोज्ञनाभिः साव्यत्यगाद् अन्यवधूर्भवित्री నృపమితి సవర్తోంభస్రమర ఆవర్తమనోజా నా య సా ఇదీసమ్యా అన్యవూ అన్యపత్త్రీ భావి సా కరీ తమ్ నృపం సాగరగామిని సాగరం స్రోతో వహా నది మార్గవశాత్ ఉపేతం ప్రాప్తం మహీధరం పర్వతమివ వ్యత్య గత అంగ్లిష్టభుజం భుజిష్యా నామ కలింగనాథం ఆసేదు సాదితత్రుపక్ష అథేతి అథ భుిష్యాంకరీసునందకింకరీ మత అంగదాశ్లిష్టభుజం కేయూరనద్ధబాహు సాధిత్రుపక్షం వినాశితర్గం హేమాంగదం నామనాథం ఆసేదుషీం ఆసన్నా अबालेन्दुमुखीम् पूर्णेन्दुमुखीम् बालाम् इन्दुमतीम् बभाषे असौ महेन्द्राद्रिसमानसारः पतिर्महेन्द्रस्य महोदधेश्च यस्य क्षरत्सैन्यगज्छलेन यात्रासु यातीव पुरो महेन्द्रः असाविति महेन्द्राद्रेः समानसारः तुल्यसत्त्वः असौ हेमाङ्गदः महेन्द्रस्य नाम कुलपर्वतस्य महोदधेश्च पतिः स्वामी महेन्द्रमहोदधी एव अस्य गिरिजलदुर्गे इति भावः यस्य यात्रासु क्षरतां मदस्राविणां सैन्यगजानां छलेन महेन्द्रः महेन्द्राद्रिः पुरः अग्रे यातीव अद्रिकल्पाः अस्य गजाः इत्यर्थः ज्याघातरेखे सुभुजो भुजाभ्याम् बिभर्तियश्चापभृताम् पुरोगः रिपुश्रियाम् साञ्जनबाष्पसेके बन्दीकृतानामिव पद्धती द्वे याघाते इति सुभुजा चापबुरताम पुरोगाह धनुधाराग्रेशराह यहां बंदीकुरतानाम प्रग्रहोपग्रहो प्रग्रहोपक्रहो बंदियाम इत्यमराह दिपुश्रियाम सांजनाह बाश्पसे कहा ययोह ते कज्जलमिश्राश्रुसिक्ते पद्धति इव द्वे याघातानाम मोर्वीकिनानाम रेखे राजी भुजाभ्यां बिभर्ति द्विवचनात् सव्यसाचित्वं गम्यते रिपुश्रियाम् भुजाभ्याम् एव आहरणात् तद्गतरेखयोः तत्पद्धतित्वेन उत्प्रेक्षा तयोः श्यामत्वात् साञ्जनाश्रुसेकोक्तिः यमात्मनः सद्मनिसन्निकृष्टः मन्द्रध्वनित्याजितयामतूर्यः ప్తన సద్మని సుప్తం యేమాంగదం సన్నికృష్ట సమీపస్థ అతయివ ప్రతయనై దృశ్యవీచి మంద్రేణీరేణ మంద్రస్ గంభీరేమర

अनेन सार्धं विहराम्बुराशेः तीरेषु तालीवनमर्मरेषु द्वीपान्तरानीतलवङ्गपुष्पैः अपाकृतस्वेदलवामरुद्भिः अनेनेति अनेन राज्ञा सार्धम् तालीवनैः मर्मरेषु మర్మరేతి ధ్వనత్సు అథ మర స్వనితే వస్త్రపర్ణరవచనారశబ్ద గుణిపరత్వ ప్రయోగావసేయమ్ అంబురాశే సముద్రస్ తీరేషు ద్వీపాంతరే్య ఆనీతంగుమాని ఎై తై లవంగం దుమంర మరుద్భి వాతై अपाकृताः प्रशमिताः स्वेदस्य लवाः बिन्दवः यस्याः सा तथाभूता सती त्वम् विहर क्रीड प्रलोभिताप्याकृतिलोभनीया विदर्भराजावरजातयैवम् तस्मादपावर्ततदूरकृष्टा

పాండ్య పాండ్యంసయ అర్పితంతింబా హారా యరిచందన గోశీర్షాఖ్యందనైపర్ణి గోశీర్షే హరిచందనమస్త్రియామర క్లృప్తరాగ సిానులేపన అయూనా రాజా పాండ్యాండో జనపదశబ్దా డ్యణ్వ इति ड्यण्प्रत्ययः तस्य राजन्यपत्यवत् इति वचनात् बालातपेन रक्ताः अरुणाः सानवः यस्य सः सनिर्झरोद्गारः प्रवाहस्यन्दनसहितः वारिप्रवाहो निर्झरो झरः इत्यमरः अद्रिराजः एव आभाति विन्ध्यस्य संस्तम्भयितामहाद्रेः निःशेषपीतोसिन्धुराजः प्रीत्याश्वमेधावभृथार्द्रमूर्तेः सौस्नातिको यस्य भवत्यगस्त्यः विन्ध्यस्येति विन्ध्यस्य नाम्नः महाद्रेः तपनमार्गनिरोधाय वर्धमानस्य इति शेषः संस्तम्भयिता निवारयिता निःशेषं पीता उज्जिता पुनस्त सिंधुराज स्रेन सह अगस्त अश्वेध से अवभृथे दीक्षाते कर्मि दीक्षावभृथो येमर आर्द्रमूर्ते स्नाथ यंड्य प्रीतिया स्नेह न तो दाक्षिण्य सुस्ना इति सौस्नाति भवति पृच्छतौ सुस्नातादिभ्यः इत्युपसङ्ख्यानात् ठक् अस्त्रं हरादाप्तवता दुरापम् येनेन्द्रलोकावजयाय दृप्तः पुरा जनस्थानविमर्दशङ्की सन्धाय लङ्काधिपतिः प्रतस्थे అస్త్రమితి పురా పూర్వం జనస్థాన ఖరాలయ విమర్దశ దృప్త లంకాధిపతి రావణ దురాపం దుర్లభం అస్త్రం బ్రహ్మశిరోనామకం హరాదాప్తవత హరాప్తవత్య సంధాయ ఇంద్రలోకావజయాయ ఇంద్రలోకం జేతుం ప్రతస్థే ఇంద్రవిజయన రావణ్యా विजयता इत्यर्थः अनेन पाणौ विधिवद्गृहीते महाकुलीनेन महीव गुर्वी रत्नानुविद्धार्णवमेखलायाः दिश पत्नी भव दक्षिणस्याः अनेनेति महाकुलेनेन महाकुले जातेन महाकुलात् अञ्खयौ इति खञ्प्रत्ययः अनेन पाण्ड्येन पाणौ त्वदीये विधिवत् यथाशास्त्रं गृहीते सति गुर्वी गुरुः वोतो गुणवचनात् इति ङीष् महीव रत्नैः अनुविद्धः व्याप्तः अर्णवः एव मेखला यस्याः तस्याः इदं विशेषणं मह्याम् इन्दुमत्याम् च योज्यम् दक्षिणस्याः दिशः सपत्नी भव अनेन सपत्न्यन्तराभावः ध्वन्यते ताम्बूलवल्ली परिणद्धपूगास्वेलालतालिङ्गितचन्दनासु तमालपत्रास्तरणासुरन्तुम् प्रसीदशश्वन्मलयस्थलीषु ताम्बूलेति తాంబూలవల్లీభ నాగవల్లీభ పరిణద్ధా పరిరబ్ పూగా క్రముకాాసు తాసూ తాంబూలవల్లీ తాంబూలీ నాగవల్ల్యోంటాతు పూగ క్రముకర ఏలాిత మలయజా యాసు తాసు గంధసారో మలయజో భద్రశ్రీశనోస్ ర తమాలస్ తాపి పే ఆ తాస కాస్కంధస్తమాల సత్ోపి మలయస్థలీషు శత్ ముహు స రంతు ప్రసీద అనుకూలా ఇందీవరశ్యామతనునృపసౌ ోచనాగరీరయ योगस्तडित्तो यदयोरिवास्तु इन्दीवरेति असौ नृपः इन्दीवरश्यामतनुः त्वं रोचना गोरोचनेव गौरी शरीरयष्टिः यस्याः सा ततः तटित्तोयदयोः विद्युन्मेघयोः इव वाम् युवयोः योगः समागमः अन्योन्यशोभायाः परिवृद्धये अस्तु स्वसुर्विदर्भाधिपतेस्तदीयः लेभेऽन्तरम् चेतसिनोपदेशः दिवाकरादर्शनबद्धकोशे नक्षत्रनाथाम् श्रुरिवारविन्दे स्वसुरिति विदर्भाधिपतेः भोजस्य स्वसुः इन्दुमत्याः चेतसि तदीयः सुनन्दासम्बन्धी उपदेशः वाक्यं दिवाकरस्य अदर्शनेन बद्धकोशे मुकुलिते अरविन्दे नक्षत्रनाथांशुः चन्द्रकिरणः इव अन्तरम् अवकाशं, न लेभे सञ्चारिणी दीपशिखेव रात्रौ यम् यम् व्यतीयाय पतिंवरा सा नरेन्द्रमार्गाट्ट इव प्रपेदे विवर्णभावम् स भूमिपालः सञ्चारिणीति पतिंवरा सा इन्दुमती रात्रौ सञ्चारिणी दीपशिखेव यम् यम् भूमिपालम् व्यतीयाय अतीत्यगता स स भूमिपालः सः सर्वः इत्यर्थः नित्यवीप्सयोः इति वीप्सायाम् द्विर्वचनम् नरेन्द्रमार्गे राजपथे अट्टाख्यः गृहभेदः इव स्यादट्टः क्षौमम् अस्त्रियाम् इत्यमरः विवर्णभावं विच्छायत्वम् अट्टस्तु तमोवृतत्वम् प्रपेदे तस्याम् रघोसूनुरुपस्थितायाम् वृणीतमाम् नेति समाकुलो समाकुलोऽभूत् वामेतरः संशयमस्य बाहुः केयूरबन्धोच्छ्वसितैर्नुनोद तस्यामिति तस्याम् इन्दुमत्याम् उपस्थितायाम् आसन्नायाम् सत्याम् रघोः सूनुः अजः माम् वृणीत न वा इति, इति समाकुलः संशयितः अभूत् अथ अस्य अजस्य वामेतरः वामादितरः दक्षिणो बाहुः बध्यते अत्रेति केयूरबन्धः अङ्गदस्थानम् तस्य उच्छ्वसितैः स्फुरणैः संशयम् नुनोद तं प्राप्य सर्वावयवानवद्यं व्यावर्ततान्योपगमात्कुमारी न हि प्रफुल्लम् सहकारमेत्य वृक्षान्तरम् काङ्क्षति षट्पदाली तमिति कुमारी सर्वेषु अवयवेषु अनवद्यम् अदोशं तम् अजम् प्राप्य अन्योपगमात् राजान्तरोपगमात् व्यावर्तत निवृत्ता तथाहि षट्पदाली भृङ्गावलिः ప్రఫుల్లతీతి ప్రఫుల్లం వికసితం పుష్పితం ప్రపూర్వాత్ ఫుల్లతే పచాద్యచ్ ఫలతేస్ ప్రఫుల్తీ పఠత్యం ప్రాక్ సహకారం చోత విశేషం ఏత్య ఆమ్రశ్చూతో రసాలసౌ సహకారోతి సౌరభ इत्यमरः वृक्षान्तरम् न काङ्क्षति नहि सर्वोत्कृष्टवस्तुलाभेऽपि वस्त्वन्तरस्य अभिलाषः स्यात् इत्यर्थः तस्मिन्समावेशितचित्तवृत्तिम् इन्दुप्रभाम् इन्दुमतीमवेक्ष्य प्रचक्रमे वक्तुमनुक्रमज्ञा तस्मिन्निति तस्मिन् अजे समावेशिता सङ्क्रामिता चित्तवृत्तिः यया ताम् इन्दोः प्रभेव प्रभा यस्यास्ताम् आह्लादकत्वात् इन्दुसाम्यम् इन्दुमतीम् अवेक्ष्य अनुक्रमज्ञा वाक्यपौर्वापर्याभिज्ञा सुनन्दा इदं वक्ष्यमाणं सविस्तरं सप्रपञ्चं प्रथने वावशब्दे इति घञञो निषेधात् रूदोरप् इत्यप्रत्ययः विस्तारो विग्रहो व्यासः स च शब्दस्य विस्तरः इत्यमरः वाक्यम् वक्तुम् प्रचक्रमे इक्ष्वाकुवंश्यः ककुदं नृपाणाम् ककुत्स्थ इत्याहितलक्षणोऽभूत् काकुत्स्थशब्दम् यत उन्नतेच्छाः श्लाघ्यम् दधत्युत्तरकोऽसलेन्द्राः इक्ष्वाक्विति इक्ष्वाकोः मनुपुत्रस्य वंश्यः वंशे भवः नृपाणाम् ककुदम् श्रेष्ठः ककुच्चकुदम् श्रेष्ठे वृषांसे राजलक्ष्मणि इति विश्वः आहितलक्षणः प्रख्यातगुणः गुणैः प्रतीते तु कृतलक्षणाहितलक्षणौ इत्यमरः ककुदि वृषांसे तिष्ठतीति ककुत्स्थः इति प्रसिद्धः कश्चित् राजा अभूत् यतः ककुत्स्थात् आरभ्य उन्नतेच्छाः महाशयाः महेच्छस्तु महाशयः इत्यमरः उत्तरकोसलेन्द्राः राजानः दिलीपादयः श्लाघ्यं प्रशस्तम् ककुस्थस्य अपत्यं पुमान काकुस्थः इति शब्दं संज्ञां दधति बिभ्रति तन्नाम संस्पर्शोऽपि वंशस्य कीर्तिकरः इति भावः पुरा किल पुरञ्जयो नाम साक्षात् भगवतः विष्णोः अंशावतारः कश्चित् ऐक्ष्वाकः राजा देवैः सह समयबन्धेन देवासुरयुद्धे महोक्षरूपधारिणः महेन्द्रस्य ककुदि पिनाकिलीलया निखिलम् असुरकुलम् निहत्य ककुत्स्थसञ्ज्ञाम् लेभे इति पौराणिकी कथा अत्र अनुसन्धेया वक्ष्यते च अयमेवार्थः उत्तरश्लोके महेन्द्रमास्थाय महोक्षरूपम् यः संयतिप्राप्तपिनाकिलीलः चकारबाणीरसुराङ्गनानाम् गण्डस्थलीः प्रोषितपत्रलेखाः महेन्द्रमिति यः ककुत्स्थः संयति युद्धे महान् उक्षाः महोक्षः अचतुर इत्यादिना निपातः तस्य रूपम् इव रूपं यस्य तम् महेन्द्रम् आस्थाय आरुह्य अत एव प्राप्ता पिनाकिनः ईश्वरस्य लीला येन सः तथोक्तः सन् बाणैः असुराङ्गनानां गण्डस्थलीः प्रोषितपत्रलेखाः निवृत्तपत्ररचनाः चकार तद्भर्तॄन् असुरान् अवधीदित्यर्थः न हि विधवाः प्रसाध्यन्ते इति भावः ऐरावतास्फालनविश्लथं यः ఉపేయుష సఘట్యంగదమంగదేన ఉపేయూష స్వామపితిమగ్ర అర్ధాసన గోత్ర ఐరావతే కకూత్స్థరవత్య స్వర్గజస్ ఆస్ఫాన తాడన విశ్లథం శిథిలం అంగదం ఐంద్రం అంగదేన స్వకీయన సంఘట్టయన్ సహర్షయన్ స్వాగ్ర్యా శ్రేష్టా మూర్తిం ఉపేయోి ప్రాప్త్యా గోత్రభిద్ర అర్ధం ఆసనస్ అర్ధాసనం అర్ధం నపుంసకం సమాస అధిత అధిష్ఠాన్ స్థాదిషు అభ్యాసేన వ్యవాపిం

अतिष्ठदेको न शतक्रतुत्वे शक्राभ्यसूया विनिवृत्तये यः जात इति उरुकीर्तिः महायशाः कुलप्रदीपः वंशप्रदीपकः दिलीपः नृपतिः तस्य ककुस्थस्य कुले जातः किल यः दिलीपः शक्राभ्यसूया विनिवृत्तये न तु अशक्त्या इति भावः एकेन ऊनाः शतम् क्रतवः यस्य सः एकोनशतक्रतुः तस्य भावे तत्त्वे अतिष्ठत् इन्द्रप्रीतये शततमं क्रतुम् अवशेषितवान् इत्यर्थः यस्मिन् शासति शासतिवाणिनीनाम् निद्राम् विहारार्धपथे गतानाम्

इति विश्व वाणिन्यो नर्तकी दूत्यौ इत्यमरश्च अंशुकानि वस्त्राणि वातोपि नाश्रंसयत् नाकंपयत् आहरणाय अपहर्तुं कः हस्तं लम्बयेत् तस्य आज्ञासिद्धत्वात् अकुतोभयसञ्चाराः प्रजाः इत्यर्थः अर्धश्च असौ पन्थाश्चेति विग्रहः समप्रविभागे प्रमाणाभावात् न पुत्रो रघुस्तस्य पदं प्रशास्ति महाक्रतोर्विश्वजितः प्रयोक्ता चतुर्दिगावर्चितसम्भृताम् यः मृत्पात्रशेषामकरोद्विभूतिम् पुत्र इति विश्वजितः नाम महाक्रतोः प्रयोक्ता अनुष्ठाता तस्य दिलीपस्य पुत्रः रघुः पदं पैत्र्यमेव प्रशास्ति पालयति यः रघुः चतसृभ्यः दिग्भ्यः आवर्जिता हृता सम्भृता सम्यग्वर्धिता च या चतुर्दिगावर्जितसम्भृता ताम् विभूतिं सम्पदम् वृत्पात्रमेव शेषः यस्याः ताम् अकरोत् विश्वजिद्यागस्य सर्वस्वदक्षिणाकत्वात् इत्यर्थः आरुढमद्रीनुदधीन् वितीर्णम् भुजङ्गमानाम् वसतिम् प्रविष्टम् ऊर्ध्वम् गतम् यस्य न चानुबन्धि यशः परिच्छेत्तुमियत्तयालम् ఆరుఢం అద్రీన్ ఆరుఢం ఉదధీన్విర్ణం అవగాఢం సకలభూగోళవ్యాపకం భుజంగమానా వసతిం పాతాళం ప్రవిష్టం ఊర్ధ్వం స్వర్గాకం గతం వ్యాప్తం ఇథర్వీవ్యాపి అనుబ్నీతి అనుబంధి చ అవిేది కాళత్రయవ్యాపకే అత ఏ एवम्भूतम् यस्य यशः इयत्तया देशतः कालतो वा केनचिन्मानेन परिच्छेत्तुम् परिमातुम् नालं न शक्यम् असौ कुमारस्तमजोऽनुजातः त्रिविष्टपस्येव पतिं जयन्तः गुर्वीम् धुरं यो भुवनस्य पित्रा असाविति असौ अजाख्यः कुमारः त्रिविष्टपस्य स्वर्गस्य पतिम् इन्द्रम् जयन्तः इव जयन्तः पाकशासनिः इत्यमरः तम् रघुम् अनुजातः तस्मात्जातः इत्यर्थः तज्जातोऽपि तदनुजातः भवति जन्यजनकयोः आनन्तर्यात् ग्यर्थकर्मकश्लिषशीस्था वसजनुहजी क्ता सोपसृष्टवात्कर्मक आह चूत्रे वृत्ति श्लिषादय सोपसृष्टा सकर्मका दम्य शिक्षणीस्थ यहाज गुर्वी भुवन से धुरम धुण धुरंधरेण चिर निरूेन पित्रा सदृशं तुल्यम् यथा तथा बिभर्ति यथा कश्चित् वत्ससरोऽपि धुर्येण महोक्षेण समम् वहतीति उपमालङ्कारः ध्वन्यते दम्यवत्सतरौ समौ इत्यमरः कुलेन कान्त्या वयसानवेन गुणैश्च तैस्तैर्विनयप्रधानैः

కం బహునా రత్నం కాన సమాగతు లోట్ రత్న కాంచనయోరివ అత్యంత అనుూప్రాత్ యువయో సమాగ ప్రార్థ్యత సునందే లజ్జాంతనూకృత్య నరేంద్రకన్యా దృష్ట్యామల ప్రత్యగ్రహీత్ సంవరణ స్రజే తనందావనస్ అవసానే అంతే నరేంద్రకన్యా ఇందుమతి లజ్జాం తనూకృత్య సంకోచ్య ప్రసాదేన మనఃప్రసాద అమలయా ప్రసన్న దృష్ట్యా సంవరణ స్రజా स्वयंवरार्थं सजेव कुमारम् अजं प्रत्यग्रहीत् स्वीचकार सम्यक् सानुरागम् अपश्यत् इत्यर्थः सा यूनि तस्मिन्नभिलाषबन्धम् शशाकशालीनतया न वक्तुम् रोमाञ्चलक्ष्येण स गात्रयष्टिम् ित्त्वा निराक्रामदरालकेश्याः सेति सा कुमारी यूनि तस्मिन् अजे अभिलाषबन्धम् अनुरागग्रन्थिम् शालीनतया अधृष्टतया स्यादधृष्टे तु शालीनः इत्यमरः शालीनकौपीने अधृष्टाकार्ययोः इति निपातः वक्तुं न शशाक तथापि अरालकेश्याः सः अभिलाषबन्धः रोमाञ्चलक्ष्येण पुलकव्याजेन व्याजोपदेशो लक्ष्यञ्च इत्यमरः गात्रयष्टिम् भित्त्वा निराक्रामत् सात्विकाविर्भावलिङ्गेन प्रकाशितः इत्यर्थः तथागतायाम् परिहासपूर्वम् वेत्रभृदा बभाषे न्यत इत्यथैना वधूरसूयाकुटिलम् ददर्श तथेति सख्याम् इन्दुमत्याम् तथागतायाम् तथाभूतायाम् दृष्टानुरागायाम् सत्याम् इत्यर्थः सखी सहचरी सख्यशिश्वीति भाषायाम् इति निपातनात् ङीष् वेत्रभृत् सुनन्दा हे आर्ये पूज्ये अन्यतः अन्यं प्रति व्रजामः इति परिहासपूर्वम् आबभाषे अथ वधूः इन्दुमती एनाम् सुनन्दाम् असूयया रोषेण कुटिलं ददर्श अन्यगमनस्य असह्यत्वात् इत्यर्थः सा चूर्णगौरम् रघुनन्दनस्य धात्रीकराभ्याम् करभोपमोरूः आसञ्जयामास यथा प्रदेशम् कण्ठे गुणम् मूर्तमिवानुरागम् सेति करभः करप्रदेशविशेषः मणिबन्धात् आकनिष्ठम् करस्य करभो बहिः इत्यमरः करभः उपमा ययोः तौ ऊरु यस्यासा करभोपमोरुहु ऊरु उत्तरपदा दौपम्ये इत्युंग प्रच्छयः सा कुमारी चूर्णेन मंगलचूर्णेन गौरम लोहितम गुणम स्रजम मूर्तम मूर्तिमंतम अनुरागमिव धात्र्याः उपमातुह सुनंदायाः कराभ्याम रघुनंदनस्य अजस्य कंठे यथा प्रदेशम यथा आसञ्जयामास आसक्तम् कारयामास न तु स्वयम् आससञ्ज अनौचित्यात् तया स्रजा मङ्गलपुष्पमय्या विशालवक्षःस्थललम्बया सह अमंस्तकण्ठार्पितबाहुपाशाम् विदर्भराजानरजाम्बरेण्यः तयेति वरेण्यः वरणीयः उत्कृष्टः वृज एण्यः सः अजः मङ्गलपुष्पमय्या मधुकादिकुसुममय्या विशालवक्षस्थले लम्बया लम्बमानया तया प्रकृतया स्रजा विदर्भराजावरजाम् इन्दुमतीम् कण्ठार्पितौ बाहू एव पाशौ यया ताम् अमंस्त मन्यतेर्लुङ् बाहुपाशकल्पसुखम् अन्वभूदित्यर्थः शशिनमुपगतेयं कौमुदी मेघमुक्तम् जलनिधिमनुरूपं जह्नुकन्यावतीर्णा इति समगुणयोगप्रीतयस्तत्र पौराः श्रवणकटुनृपाणामेकवाक्यम् विवव्रुः शशिनमिति तत्र स्वयंवरे समगुणयोः तुल्यगुणयोः इन्दुमतीरघुनन्दनयोः योगेन प्रीतिः येषाम् ते समगुणयोगप्रीतयः पौराः पुरेभवाः जनाः इयम् अजसङ्गता इन्दुमती मेघैः मुक्तं शशिनं शरच्चन्द्रम् उपगता कौमुदी अनुरूपं सदृशं जलनिधिम् अवतीर्णा प्रविष्टा जह्नुकन्या भागीरथी तत्सदृशी इत्यर्थः इत्येवम् नृपाणाम् श्रवणयोः कटु परुषम् एकम् अविसंवादि वाक्यम् एकवाक्यं विवव्रुः विवव्रुः मालिनीवृत्तम् प्रमुदितवरपक्षमेकतस्तत्क्षितिपतिमण्डलमन्यतो वितानम् उषसि सर इव प्रफुल्लपद्मम् कुमुदवनप्रतिपन्ननिद्रमासीत् प्रमुदितेति एकतः एकत्र प्रमुदितः हृष्टः वरस्य जामातुः पक्षः वर्गः यस्य तत् तथोक्तम् अन्यत्र अन्यतः अन्यत्र वितानम् शून्यं भग्नाशत्वात् అప్రహృష్టం తితిపతిమండలం ఉషసి ప్రభా ప్రఫుల్లపద్మం కుదవన ప్రతిపన్న నిద్ర ప్రాప్తనిమీలనం సర ఇవ సరస్తుల్యం ఆసీత్ పుష్పి మహామహోపాధ్యాయకలమల్లినాథసూరి విరచీవినీసమాఖ్యయా వ్యాఖ్యయా సమే మహాకవి మహాకవిశ్రీకాళిదాసృత రఘువంశే మహాకావ్యే స్వయంవరవర్ణనో సర్గః